तत् कानामपक्षधर्मता इति जिज्ञासायां मतभेदः अस्ति. प्राचीनानाम् अन्यन्मतं, नवीनानाम् अन्यन्मतमस्ति. गङ्गेशोपाध्यायानां तावत् इयं शैली यत् पूर्वपक्षमुपस्थाप्य का पक्षता अथवा का व्याप्तिः, व्याप्तिः निरूप्यते, पक्षधर्मता निरूप्यते इत्यादिकम् उपक्रम्य इदन्न भवति, इदन्न पक्षतास्वरूपम्, इदन्न व्याप्तिस्वरूपम् इति पूर्वं पूर्वपक्षं च निषेधं कृत्वा तदनन्तरम् उच्यते, अत्रोच्यते इत्यादिना सिद्धान्तकल्पः उपस्थाप्यते इति इयं रीतिः गङ्गेशोपाध्यायानां सर्वत्र दृश्यते. पक्षतानिरूपणेऽपि पक्षतानिरूप्यते इत्युपक्रम्य पूर्वपक्षः निषेधार्थं, खण्डनार्थम् उपस्थाप्यते, न तावत् सन्दिग्धसाध्यधर्माधर्मी पक्षः. अर्थात् साध्यसन्देहः पक्षता इति यत् प्राचीनानां मतं तन्न युक्तम् इति प्रथमवाक्यस्य अर्थः भवति. वस्तुतः तत्त्वचिन्तामणिकारैः सन्दिग्धसाध्यधर्माधर्मी इत्यनेन इति कथनेन सन्देहविषयीभूतसाध्यवत्त्वम् इत्यर्थः प्राप्यते. परन्तु अयमर्थः युक्तो न भवति, यथाश्रुतार्थः न परिग्राह्यः, यतोहि क्वचित् अतीतेनापि क्वचित् अनागतेनापि हेतुना अनुमितिः भवति. परन्तु अथवा क्वचित् अनागतस्य साध्यस्य क्वचित् अतीतस्यापि साध्यस्य अनुमितिः भवति. परन्तु पक्षतायाः साध्यरूपत्वे अनुमितेः प्राक् तादृशस्य साध्यस्य सन्देहविषयीभूतस्य साध्यस्य अभावात् अनुमितिः न स्यात् पक्षतारूपकारणस्य अभावात्. अतः तद्व्याख्याकारैः रघुनाथशिरोमणिभिः तीतिकारम् इति नाम इति अभिधानेनापि प्रथितैः अस्य परिष्कारः एवं कृतः साध्यसन्देहपक्षता इति. सन्देहविषयीभूतसाध्यवत्त्वम् इत्यस्य स्थाने साध्यसन्देहपक्षता इत्युक्तं. स चापि सन्देहः कीदृशः अपेक्षितः, यः सन्देहः साध्येन निवर्त्यो भवति. तस्मात् साध्यसन्निश्चयनिवर्त्यः यः सन्देहः स एव पक्षता इति भवति. इदानीं पर्वतो वह्निमान् इत्यनुमितौ जननीयायां पर्वतो वह्निमान्न वा इति सन्देहपक्षता. यतोहि पर्वते वह्निं सन्निधानः एव पर्वते वह्निम् अनुमिनोति. अनुमितेः प्राक् सन्देहः अपेक्षितः, सन्देहावशादेव अनुमितिः भवति इति प्राचीनानाम् अनुभवः अस्ति. तस्मात् पर्वतो वह्निमान्न वा इति सन्देहे जाते पर्वतो वह्निमान् इत्यनुमितिः उत्पद्यते. अयं सन्देहः कीदृशः अस्ति, साध्यनिश्चयेन निवर्त्यः अस्ति. पक्षे यः साध्यनिश्चयः पर्वतो वह्निमान् इत्याकारकनिश्चयः तादृशनिश्चयेन अयं संशयः निवर्त्यते. पर्वतो वह्निमान् इति निश्चये जाते पर्वतो वह्निमान्न वा इति संशयः निवर्त्यते. तस्मात् अयं संशयः पर्वतो वह्निमान् इत्याकारक अनुमितिं प्रति कारणीभूतः पक्षता भवति. अतस्मात् साध्यनिर्णयनिवर्त्यत्वे सति संशयत्वम् इति पक्षतायाः पूर्वपक्षरीत्या प्राचीनरीत्या लक्षणं निष्पद्यते. अत्र दलकृत्यप्रदर्शनप्रसङ्गे यदि साध्यनिश्चयनिवर्त्यत्वम् इत्येव उच्यते, संशयपदं नोपादीयते, तर्हि बाधनिश्चये अतिव्याप्तिस्या. यथा साध्यनिश्चयेन संशयः निवर्त्यते तथैव बाधनिश्चयोऽपि निवर्त्यते. संशये तावत् कोटिद्वयं भवति, साध्यसंशयः साध्यतदभाव उभयकोटिकः भवति. तत्र या साध्याभावकोटिः तां प्रति साध्यवत्तानिर्णयः प्रतिबन्धको भवति. किमर्थम् इत्युक्तौ तद्वत्ता बुद्धिं प्रति तदभाववत्ता बुद्धिः प्रतिबन्धका इति स्वीक्रियते.
पर्वतो वह्निमान इति या बुद्धिः सा पर्वते वह्निमत्ता बुद्धिः अस्ति संशये पर्वतो वह्निमान वह्निभाववान् वा इत्याकारके पर्वते वह्निभावोऽपि अवगाह्यते तस्मिन् अंशे पर्वतो वह्निमान इति निश्चयः संशयं प्रति प्रतिबन्धको भवति तुल्यरीत्या बाधनिश्चये पक्षे साध्याभावः अवगाह्यते तां बुद्धिं प्रति पर्वतो वह्निमान इति निश्चयः प्रतिबद्ध्यो भवति एवञ्च साध्यनिश्चये निश्चय प्रतिबद्ध्यत्वमात्रोक्तो बाधनिश्चयेऽपि पक्षतायाः लक्षणं गच्छेत् बाधनिश्चये विद्यमानेऽपि अनुमितिः स्यात् इत्यापत्तिः बाधनिश्चये तु विद्यमाने अनुमितिः न भवति अनुमितिं प्रति बाधनिश्चयस्य प्रतिबन्धकत्वात् अतः संशयपदं बाधनिश्चयस्तु न संशयः अपि तु निश्चयः निश्चयस्य लक्षणं संशयान्यत्वे स्थिति ज्ञानत्वं संशयान्यत्वाभावात् पर्वतो वह्निभाववान् इति निश्चयः संशयपदेन धर्तुं न शक्यते तर्हि संशय इत्येव अस्तु संशयः पक्षता इत्येतावन्मात्रोक्तो पर्वतो वह्निमान् इत्यनुमितिं प्रति पर्वतो घटवान् न वा इति संशयः पक्षता स्यात् यतोहि पर्वतो घटवान् न वा इति उदासीनेऽपि संशये संशयत्वमस्ति अतः साध्यनिश्चयनिवर्त्यत्वम् अपि वक्तव्यं साध्यनिश्चयनिवर्त्यत्वं तु तस्मिन् नास्ति अत्र पर्वतो वह्निमान् इति निश्चयेन घटवद्भूतलं न वा भूतलं घटवन्न वा इति निश्चयस्तु इति संशयस्तु न निवर्त्यते इदानीं पुनः इयम् आशङ्का भवति यथा तद्वत्ता बुद्धिं प्रति तदभाववत्ता बुद्धिः प्रतिबन्धिका भवति तथैव तदभावव्याप्यवत्ता बुद्धिः अपि प्रतिबन्धि